ब्रह्मणास्पति ब्रह्मभूतपुरातमामुखे आत्मनियं समर्पयामि तदा दशकाष्ठायुक्त्वा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ब्रह्मादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ ध्यातो वैष्णवयो भवसानमूर्जेर्धातना ॐ शन्नो मित्रः शम्वरुणः शन्नो भवत्वन्यवा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मामृतं वीर्याणि प्रवोचं यः पार्थिवानि विपपेन जागुंसयो अस्मभाय धुत्तरगुंसधस्तं विचक्रमाणस्त्रे भोरुगायो विष्णोरराटमसि विष्णोः मुष्टमसि विष्णोस्य प्रेस्तो विष्णोस्युरसि विष्णोऽप्रोमसि वैष्णोमसि विष्णवे त्वा तदस्य प्रियमभिपादोऽस्य नरो यत्रा देवयमो वदन्ति रुद्रवस्य दैवं दुरिस्तविष्णोपदे परमेवस्य उत्सः तदद्विष्णुस्वमदवीर्याय वृषोडभीमम् उदरो गिरिष्ठाः यस्यो ऋषिषु विक्रमणेषु दीक्षयन्ति भुवनानि विश्वाः परोमात्र नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणा प्रजापतय प्रजायन्ते नारायणे प्रवर्तन्ते नारायणे प्रणीयन्ते वेददृग्वेदहितो योधीते ओमतनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यद्भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद उपनिषत् एतद्यजुर्वेदशिरो योधीते ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्ठात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षरादि एतद्वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवसर्ववायुरेति विन्धते प्रजापत्यं रायस्पौषं गौपत्यं ततो मृतत्वमश्नुते इति एवं वेद विद्युपनिषत् वेदतामवेदशिरो यो
गीते ॐ प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकाल उकारमकाल इति तानि